त्रयोविंशः सर्गाः। राक्षसी प्रेरणम्। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं। प्रजापतीनां षण्णान्तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपात् मार्जार सदृशेक्षणा। येन देवास्त्रयस्त्रिंशदेवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता भर्त्सयन्ती तदा घोरम् इदं वचनमब्रवीत्। वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तितः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लिप्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासाञ्च महाभागान् त्वाम् उपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वाम् उपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमर्थराक्षसेन्द्रस्य भार्या त्वं नेच्छसे धमे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति स्मायतापाङ्गे किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वैभयात् शैलाश्च शुभ्रुः पानीयं जलजाश्च यदेच्छति। तस्य नैऋतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं
भार्यार्थे रावणस्य हि साधु ते तत्त्वतो देवि कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि इति श्रीमद् रामायणे सुन्दरकाण्डे 23 सर्गाः।